Hare Krishna, everyone. Today we will learn further important verses from Srimad Bhagavan. We are in the 7th canto, 6th chapter, first shloka. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Om Namo Bhagavate Vasudevaya. प्रहलादा instructs his नहीं आपको सिर्फ सुनना है ये प्रहलाद instructs his demoniac schoolmates ये अध्याय का नाम है 7.6.1 repeat after me श्री प्रहलाद उवाच श्री प्रहलाद उवाच कौमारः आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तत् अपि अध्रुवम् अर्थदम् कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तद् अप्यध्रुवम् अर्थदम् कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तद् अप्यध्रुवम् अर्थदम् पूरा श्लोक कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तद् अप्यध्रुवम् अर्थदम् Translation. Prahlad Maharaj said, one who is sufficiently intelligent should use the human form of body from the very beginning of life. In other words, from the tender age of childhood, to practice the activities of devotional service, giving up all other engagements. The human body is most rarely achieved, and although temporary like other bodies, it is meaningful because in human life one can perform devotional service. Even a slight amount of sincere devotional service can give one complete perfection. Tune में सीखेंगे. श्री प्रहलाद उवाच कौमार
कौमार आचरेत् प्राज्ञः कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म दुर्लभं मानुषं जन्म तदप्यध्रुवम् तदप्यध्रुवम् अर्थदम् तदप्यध्रुवम् अर्थदम् कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तदप्यध्रुवम् अर्थदम् दुर्लभं मानुषं जन्म तदप्यध्रुवम् अर्थदम् कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तदप्यध्रुवम् अर्थदम् कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इह दुर्लभं मानुषं जन्म तदप्यध्रुवम् अर्थदम् अगला श्लोक 7.6.3 सुखम अनीन्द्रियकम दैत्याः देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखम् अयत्नतः
सुखम अनीन्द्रियकम दैत्याः सुखम अनीन्द्रियकम दैत्यकं दैत्याः देह योगेन देहिनाम् देहयोगेन देहिनाम् सर्वत्र लभ्यते दैवाद् सर्वत्र लभते दैवात् यथा दुःखम् अयत्नतः यथा दुःखम अयत्नतः सुखम् अनीन्द्रियकं दैत्याः देहयोगेन देहिनाम् सुखं सुखम दैत्यकं दैत्या देहिनाम् फर्स्ट लाइन में दैत्याः बोलना, ठीक है। सर्वत्र लभ्यते दैवाद् यथा दुःखम् अयत्नतः सर्वत्र लभते पूरा श्लोक। सुखम अनीन्द्रियकम दैत्याः देहयोगेन देहिनाम् सर्वत्र लभ्यते दैवाद् यथा दुःखम् अयत्नतः सुखम Prahlad Maharaj continues, my dear friends, born of demonic families, the happiness perceived with reference to the sense objects by contact with the body can be obtained in any form of life according to one's past fruitive activities. Such happiness is automatically obtained without endeavor, just as we obtain distress also. Sukham anindriyakam daityaha Sukham anindriyakam daityaha Deha yogena dehinam Deha yogena dehinam Sarvatra labhyate daivad Sarvatra labhyate daivad Yatha dukkam ayatnataha Yatha dukkam ayatnataha Sukham anindriyakam daityaha Deha yogena dehinam Sukham anindriyakam daityaha Deha yogena dehinam
सुखम ऐन्द्रियकं देहयोगेन सर्वत्र लभ्यते दैवात् यथा दुःखम् अयत्नतः सर्वत्र लभ्यते सर्वत्र लभ्यते दैवात् यथा दुःखम् अयत्नतः सुखम् अनीन्द्रियकं दैत्याः देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखम् अयत्नतः सुखम् अनीन्द्रियकं दैत्याः देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखम् अयत्नतः योगेन देहिना लभ्यते दैवात् यथा दुःखम् अयत्नतः Next verse from chapter 9. Prahlada pacifies Lord Narasimhadeva with prayers. 7.9.10. Viprat Dvishat Gunayutat Aravindanabha Pada Aravinda Vimukhat Swapacham Varishtham Manye Tat Arpita Manaha Vachana Ihita Artha Pranam Punati Saha Kulam Na Tu Bhuri Manaha लाइन बाय लाइन अच्छे से सुनकर ठीक से दोहराना। विप्राद्विषद गुणयुतात् अरविंद नाभ विप्राद्विषद गुणयुतात् अरविंद नाभ पादारविंद विमुखात् स्वपाचम वरिष्ठम
पादारविंद विमुखात् स्वपचम वरिष्ठम पादारविन्दविमुखात् स्वपचं वरिष्ठम् मन्ये तत् अर्पित मनो वचने हितार्थ मन्ये तदर्पितमनो वचने हितार्थ मन्ये तत् अर्पित मनो वचने हितार्थ मन्ये तदर्पितमनो वचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः प्राणं पुनाति सकुलं न तु भूरिमानः प्राणं पुनाति सकुलं न तु भूरिमानः भूरी मनाह नहीं है, भूरी मानह। दो लाइन। विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् विपरद्विषाद्गुणयुतात् अरविन्दनाभ पादारविन्दविमुखात् वरिष्ठम् मन्ये तदर्पित मनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये तदर्पितमनो वचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः। पूरा श्लोक। विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पित मनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः Translation. If a Brahmana has all the 12 of the Brahmanical qualifications, as they are stated in the book called Sanat Sujata, but is not a devotee and is averse to the lotus feet of the Lord, he is certainly lower than a devotee who is a dog eater, but who has dedicated everything, mind, words, activities, wealth, and life to the Supreme Lord. Such a devotee is better than such a Brahmana because the devotee can purify his whole family, whereas the so-called Brahmana, in a position of false prestige, cannot purify even himself. Hare Krishna. There is a reference to one of the 5 wonderful texts, subparts of Mahabharata in this shloka, Sanat Sujatiyam. अपने समय में बाद में ये महाभारत के मुख्य जो अंग है वो सब थोड़ा सा जानकारी रखना. We know that Vishnu Sahasranamam and Bhagavad Gita are important from Mahabharata. The other 3 are Vidura Niti
Yaksha Prashnam, and the shlok, the one which is referred here as Sanat Sujatiyam. So these 5 are very important subtexts from Mahabharata. So let us learn in the tune, line by line. विप्राद्विषद्गुणयुतात् अरविन्दनाभ विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् पादारविन्द विमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः प्राणं पुनाति सकुलं न तु भूरिमानः दो लाइन विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः पूरा श्लोक विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्द विमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः
तु भूरिमानः। One more time. विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्दविमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः। प्राणं पुनाति सकुलं न तु भूरिमानः। आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा, ध्यान से सुनना। वर्स 7.6.1 श्री प्रहलाद उवाच कौमार आचरेत् प्राज्ञः धर्मान् भागवतानिह दुर्लभं मानुषं जन्म तत् अप्यध्रुवम् अर्थदम्। 7.6.3 सुखम् ऐनेन्द्रियकं दैत्याः देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखम् अयत्नतः। Verse number 7.9.10 विप्राद्विषद्गुणयुतात् अरविन्दनाभ पादारविन्दविमुखात् स्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः। Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare Rama, Hare Rama, Hare Rama Rama, Hare Hare, Rama